ओम श्रौत्रार्हन्ति जनिर्गुण्यैर्महर्षिभिरहर्दिवन्तोष्टूयमानोऽप्य गुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य भुवादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र ऊनसप्ततितमः पाठः अथवा नवषष्टितमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे वयं तत्र त्रयोविंशत्युत्तरशततमात् धातोः आरभ्य अष्टाविंशत्युत्तरशततमं धातुं यावत् धातूनाम् अर्थं तेषां रूपाणि च पठितवन्तः। तत्र लाखृ द्राखृ ध्राखृ शोषणालमर्थयोः इति धातुत्रयं, शाखृ श्लाखृ इति व्याप्त्यर्थे विद्यमानं धातुद्वयं च पठितं। ततः उखादयः केचन धातवः गत्यर्थकाः पठिताः तत्र न पठिष्यन्ते। तत्र उख इति प्रथमः यः धातुः तद्धातुमादाय अस्माभिः पठ्यमानम् अस्ति। तत्र च ओखति ओखतः ओखन्ति इत्यादीनि रूपाणि पुगन्तलघुपदस्य चैतन्येन लघुपदगुणे कृते अस्माभिः पठितानि। ततः लिट् लकारे तु कश्चन विशेषः पठितः अभ्यासस्यासवर्णे इति। तत्र इवर्णो वर्णान्तस्य अभ्यासस्य इयोंस्तः असवर्णे अचि इति अर्थः सूत्रस्य पठितः। असवर्णे अचि अस्ति तत्र पाठः। असवर्णोचीति अशुद्धः जातः वर्तते मूले। भवतां पुस्तके यदि असवर्णेचीति अस्ति तर्हि क्लेशः नास्ति। अस्तु, तर्हि अभ्यासस्य तत्र उवङ् भवति। उब् पुगन्तलघुपदगुणेन ओख इति लभ्यते। उव् ओख् उवोख इति रूपं सिद्धं भवति। तत्रैव उक्तं यत् प्रकृते ओख इति गुणानन्तरम् आमः अनुप्रयोगः न भवति, सन्निपातपरिभाषाविरोधात् इति। तदनन्तरं द्विवचने तत्र ऊखतुः, बहुवचने ऊखुः इति रूपद्वयम् अस्माभिः साधितं। तत्र काचित् सैद्धान्तिकचर्चा अस्माभिः क्रियमाणा आसीत्। तत्र उक्तं यत् इह सवर्णदीर्घस्य अभ्यासग्रहणेन ग्रहणात् ह्रस्वः प्राप्तः न भवति इति। एवं खलु? नाम पूर्वान्तपदभावं पुरस्कृत्य प्रकृते योऽयमेकादेशः सः पूर्वस्य अन्तवत् स्यात्। नाम पूर्वः कः? अभ्यासः वर्तते। अभ्यासवत् स्यात्। तर्हि एषः उ इति अभ्यासत्वं प्राप्नुयात् यदि पूर्वान्तपदभावेन, तर्हि अस्य उ इत्यस्य स्थाने तत्र ह्रस्वः स्यात्। उखतुः द्विवचने, बहुवचने उखुः इति च रूपं स्यात्। ह्रस्व उकारयुक्तं तु रूपमत्र अनिष्टं, तन्नापेक्षितं। सम्यक्। तदर्थं तत्र उक्तं सकृत्प्रवृत्तत्वात्। नाम उ उख अतुस् अथवा उ उख उस् इत्यवस्थायामेव पर्जन्यलक्षणप्रवृत्त्या उकारस्य, नाम ह्रस्वस्य उकारस्य एव ह्रस्वः उकारः अत्र भवति। एवं खलु? तदेव उक्तम् आङ्गत्वाद्धि पर्जन्यवल्लक्षणप्रवृत्त्या ह्रस्वे कृते ततो दीर्घः इति। एवं खलु? नाम तत्र आङ्गं वर्तते। एवं खलु? किं? ह्रस्वः इति। अपि च वारणं वर्तते। किम्? अकः सवर्णे दीर्घः। अकः सवर्णे दीर्घः अत्र वस्तुतः अन्तरङ्गशास्त्रं भवति। ह्रस्वः इति तु अङ्गापेक्षां करोति इति कृत्वा बहिरङ्गत्वं तस्य वर्तते। अतः अन्तरङ्गस्य एव प्रवृत्तिः अत्र स्यात् सवर्णदीर्घस्य। तथा चेत्
लक्ष्ये लक्षणं सकृदेव प्रवृत्ते नाम साक्षात् सवर्णदीर्घः एव यदि प्रवृत्तः तर्हि तु ह्रस्वम् आदौ न प्रवृत्तं भविष्यति। एवं खलु, ह्रस्वस्य आदौ यदि प्रवृत्तिः न भविष्यति तर्हि लक्ष्ये लक्षणं सकृदेव प्रवर्तते इति न्यायात् तत्र नाम इति न्यायस्य अप्रवृत्त्या सवर्णदीर्घानन्तरं पूर्वान्तपदभावमाश्रित्य ह्रस्वः स्यात् इति तत्र उच्यते। एवं खलु, अतः तत्र एवं न भवति। कुतः? यतोहि असिद्धं बहिरङ्गमन्तरङ्गे इत्यस्याः परिभाषायाः अपि अपवादपरिभाषा वर्तते, वारणादाङ्गं बलीयः इति। नाम वारणं यत् कार्यम् अन्तरङ्गं वा भवतु ततः आङ्गं कार्यमेव बलीयं भवति। तर्हि अत्र ह्रस्वः यत् कार्यम् अङ्गापेक्षां यत् करोति, अङ्गाधिकारे च पठितं, तस्य बलीयस्त्वं भवति। अतः प्रकृते नाम ह्रस्वकार्यम् एव आदौ पर्जन्यवल्लक्षणप्रवृत्त्या प्रवर्तते। ततः सवर्णदीर्घं विधाय पुनः ह्रस्वः न प्रवर्तते, लक्ष्ये लक्षणस्य सकृदेव प्रवृत्तिः भवति इति कारणात्। सम्यक्। तत्र अवारणादाङ्गं बलीयः इति न्यायात् इति एकं कारणमुक्तं। पुनश्च परत्वाच्च नाम ह्रस्वः इत्यस्य परत्वं वर्तते अतः अपि इति सरलतया अस्माभिः परत्वाच्च इत्यस्यापि अर्थः उक्तः। परन्तु तत्र विशेषम् आक्षेपं पुरस्कृत्य परत्वात् एतस्य विशिष्टः अर्थः कथयता आक्षेपस्य निराकरणं च कुर्वता परत्वात् इत्यस्य स्वारस्यं बोध्यमानम् अस्ति अस्माकं कृते व्याख्यात्रा। तस्मिन्नेव क्रमे वयं स्मः। एवं खलु, आदौ तु तत्र उक्तं नाम गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिषु ननु वर्णमात्रापेक्षत्वेन अन्तरङ्गतया प्रथमं सवर्णदीर्घ एव स्यात् इति ह्रस्वस्य प्रथमं प्रवृत्तिर्दुरुपपादा इत्यत आह वारणादिति। तथा च अनया परिभाषया बहिरङ्गोऽपि ह्रस्वः एव प्रथमं प्रवर्तते इति भावः। तदनन्तरम् एतावन्तं विषयं स्पष्टीकृत्य ततः अग्रिमापि एका पङ्क्तिः अस्माभिः व्याख्यायां पठिता, यत्र पूर्वपक्षः आसीत् परत्वाच्च इति। यद्यपि सरलतया परत्वाच्च इत्यस्यापि अर्थः अस्माभिः बुद्धः वर्तते, अग्रे कथयति ननु इदम् अनुपपन्नं नाम परत्वात् इति कथनं न युज्यते। कुतः? उक्तरीत्या अन्तरङ्गं सवर्णदीर्घं प्रति ह्रस्वस्य परत्वकथन अनौचित्यात्। एवं खलु, नाम उक्तरीत्या नाम अन्तरङ्गत्वं खलु बहुद्भिः प्रतिपाद्यते, कस्य? सवर्णदीर्घस्य वारणत्वात्। नाम वर्णानामेव अपेक्षां करोति, ह्रस्वः तु अङ्गस्यापि अपेक्षां करोति, अतः तस्य बहिरङ्गत्वं वर्तते। एवं खलु, तदैव कथयति नाम उक्तरीत्या अन्तरङ्गं सवर्णदीर्घं प्रति ह्रस्वस्य परत्वकथन अनौचित्यात्। नाम ह्रस्वः यः वर्तते, यद्यपि अष्टाध्यायीक्रमे तस्य परत्वमेव वर्तते, परन्तु परत्वात् तस्य प्राप्तिः भवति इति कथयितुं न शक्यते। यतोहि परापेक्षयापि अन्तरङ्गस्य बलीयस्त्वं भवति। अन्तरङ्गञ्च अत्र सवर्णदीर्घमेव भवति, अथवा अन्तरङ्गः सवर्णदीर्घः एव अत्र भवति। एवं खलु, इति चेत् नाम एवं न वक्तव्यम्। अत्र परत्वात् इत्यस्य अयमर्थः नास्ति, नाम परशास्त्रम् इति अर्थः नास्ति। कुतः? तर्हि कः अर्थः अस्ति? कथयति परत्वात् इति अपरकालप्राप्तिकत्वादिति इतः यत् समाधानमुक्तं ततः अग्रिमः पाठः इदानीम् आरब्धः भवति। एतावान् विषयः अस्माभिः गते पाठे तत्र श्रुतः। अयञ्च ऊनसप्ततितमः पाठः अस्माकं क्रमे सम्पन्नः। अधुना तावत् सप्ततितमः पाठः भ्वादिप्रकरणस्यास्य अस्माकं क्रमे अग्रे आरब्धो भवति। सम्यक्। तर्हि तत्र उच्यते परत्वात् नाम आक्षेपस्य कर्त्रा यदुक्तं यत् परापेक्षया तु
अन्तरङ्गशास्त्रस्य एव बलीयस्त्वं भवति। अतः वारणादाङ्गं बलीयः इति एकं कथयन्तु, परत्वाच्च इति न कथनीयम्, एवं खलु। परन्तु तथा न, विचिन्त्य एव इदमुक्तं वर्तते। तत्र किं नाम परत्वात् नाम परशास्त्रम् इति न। तत्र परशब्देन किं विवक्षितमस्ति इति पश्यतु, भवान् अवगच्छतु तत्र कथयति व्याख्यातः। परत्वात् इति अपरकालप्राप्तिकत्वात् इत्यर्थः। नाम अपरस्मिन् काले प्राप्तिः भवति यस्य, अथवा तादृशप्राप्तिकत्वं भवति यस्य, अपरकाल परत्वात् न अपरकालप्राप्तिकत्वात् इति अर्थः अवगन्तव्यः। नाम ह्रस्वः इति अपरकालप्राप्तिकत्वम् अत्र भजते। नाम प्रथमे काले इति एवं खलु, ह्रस्वस्य एव खलु विषय उच्यते अत्र। पूर्वमुक्तम् अन्तरङ्गं सवर्णदीर्घं प्रति ह्रस्वस्य परत्वकथन औचित्यम् एवं। तर्हि किमुक्तम्? अपरकालप्राप्तिकत्वात् इत्युक्तं। नाम पूर्वं प्रकृते सकृत् एकवारं ह्रस्वः प्रवृत्तः, पुनः सवर्णदीर्घानन्तरं ह्रस्वः न प्रवर्तते इति खलु। वारणादाङ्गं बलीयः इत्यनेन उक्तम् आङ्गं बलीयः भवति, अतः ह्रस्वस्य अस्माभिः प्रवृत्तिः कृता। तर्हि ह्रस्वस्य अपरकालप्राप्तिकत्वं नाम तदेव प्रायः पुनः पूर्वान्तवद्भावमाश्रित्य पुनः तत्र ह्रस्वः न भवति इति यदुच्यते। एकवारं नाम एकवारं तु प्रवृत्तिः जाता, पुनः प्रवृत्तिः न भवति, तत्र तु निषेधः क्रियते। परन्तु प्रथमे एव पर्याये तस्य अपरकालप्राप्तिकत्वम् अस्ति वा इति अत्र विचारः कर्तव्यः वर्तते। तस्यां स्पष्टतायाम् अत्र किञ्चित् नाम एवम् अपरकालप्राप्तिकत्वम् इति तु उक्तवान्, परन्तु वाक्यं नाम एषा पङ्क्तिः पूर्णतया स्पष्टा न जायमाना अस्ति, अतः अग्रे व्याख्यानं कुर्वन्नस्ति। अपि च इदमपि अवधेयम्, अत्र मोतिलाल् बनारसीदास् इति प्रकाशने ननु इत्यतः आरभ्य ब्रेकेट् मध्ये अर्थात् कोष्ठके यः पाठः दत्तः वर्तते, तत्र सम्पादकः कथयति पादटिप्पण्यां किं कोष्ठान्तर्गतः पाठः कपुस्तके नास्ति, नाम क्वचित् पुस्तके अयं पाठः नास्ति, तथापि अत्र क्वचित् दृश्यते, अतः स्वीकृतः। अतः तथापि वयं कोष्ठान्तर्गतं पाठमादाय एव अत्र आदायापि अत्र स्पष्टतार्थं यत्नं करिष्यामः। यदि पूर्णतया अत्र स्पष्टता न स्यात् तर्हि शेखरग्रन्थमपि वयं पठिष्यामः, यतोहि तत्रत्यः एव अत्र विचारः एषः एतेन आरब्धः वर्तते। भवतु। आं, तर्हि किं कथयति नाम आदौ पूर्वपक्षः अवगतः खलु, नाम परत्वस्य कथनस्य अनौचित्यम् अस्ति इति पूर्वपक्षिणा आक्षिप्तं, यतोहि अन्तरङ्गस्य बलीयस्त्वं भवति परापेक्षया अपि। अतः वारणादाङ्गं बलीयः इत्येव वदन्तु, परत्वात् इति मा वदन्तु इति चेत् तथा न वक्तव्यं भवतः। कुतः न वक्तव्यं? कथयति परत्वात् इति अपरकालप्राप्तिकत्वात्। नाम अत्र परत्वात्, परत्वं नाम एतस्य अष्टाध्यायीक्रमे इति परत्वम् इति न, यद्यपि तथैव अस्ति ह्रस्वः इत्यस्य, परन्तु तथापि प्रकृते अपरकालप्राप्तिकत्वम् अवगन्तव्यं परशब्देन। तत्र स्पष्टीकरोति इतोपि अग्रे कथयति अभ्यासविकारेषु परस्परं बाधकाभावेन, नाम अभ्यासविकारेषु बाध्यबाधकभावः न भवति इति कश्चन नियमः इति न प्रवर्तते एव तत्र। किमपि कञ्चन प्रबाध्य प्रवर्तेत इति नास्ति अभ्यासविकारविषये। अभ्यासस्य विकारः यदा कर्तव्यः भवति तदा। सम्यक् कथयति युगपदेव हलादिशेषे ह्रस्वे च कृते, नाम युगपदेव तत्र हलादिशेषः अपि च ह्रस्वः प्रवर्तते। कस्याम् अवस्थायां? तत्र उख् अतुस् एवं खलु। तदनन्तरं यद्यपि एतावता तत्र आं सत्यं द्वित्वं कर्तव्यं खलु, लिटितः तोरणभ्यासस्य उक् उक् अतुस्, अस्याम् अवस्थायाम् अधुना हलादिशेषः ह्रस्वः च इति उभयं युगपत् प्रवर्तते। कथयति
हलादिशेषे ह्रस्वे च यतो हि हलादिशेषः इति यत् कार्यं ह्रस्वः इति च यत् कार्यं तदुभयमपि अभ्यासविकारसम्बद्धमेव वर्तते। अभ्यासे कञ्चन विकारमेव जनयति। उख इत्यस्य ऊरूपेण अवशेषः अपि कश्चन विकारः वर्तते। ह्रस्वस्य ह्रस्वविधानमपि अथवा कस्यचित् अथवा अभ्यासस्य ह्रस्वविधानमपि कश्चन विकारः एव अस्ति। अतः अभ्यासविकारे तत्र अभ्यासविकारेषु तत्र बाध्यबाधकभावः नास्ति। सम्यक् कथयति पश्चात् प्रवर्तमानस्य सवर्णदीर्घस्य नाम हलादिशेषे हलादिशेषः ह्रस्वः इति उभयमपि प्रवृत्तं बाध्यबाधकभावं अपरिगणय्य उभयमपि प्रवृत्तं तत्र तर्हि कामचारः भवति हलादिशेषत्वम् आदौ वा ह्रस्वत्वम् आदौ वा एवं खलु यतो हि बाध्यबाधकभावः एव नास्ति अस्तु तर्हि हलादिशेषम् आदौ कुर्मः ह्रस्वं पश्चादपि कुर्मः कथयति ह्रस्वे कृते पश्चात् प्रवर्तमानस्य सवर्णदीर्घस्य तत्तु सत्यमेव अस्ति यदा हलादिशेषः भविष्यति ततः परमेव सवर्णदीर्घस्य प्राप्तिः भविष्यति सम्यक् पश्चात् प्रवर्तमानस्य सवर्णदीर्घस्य पूर्वम् अन्तरङ्गं परं बहिरङ्गम् एवं खलु तत्र पूर्वम् अन्तरङ्गत्वं भवति परं बहिरङ्गत्वं भवति। इदानीं वयम् एतत् पश्यामः अत्र ह्रस्वः तु वर्तते अग्रे हलादिशेषः इत्यस्ति खलु हलादिशेषः वर्तते सप्तमाध्यायस्य चतुर्थपादस्य षष्टितमं सूत्रं सम्यक् ह्रस्वः वर्तते चतुर्थाध्यायस्य क्षन्तव्यः ऊनषष्टितमं सूत्रं नाम ह्रस्वः अधुना अस्ति साक्षात् अग्रिममेव सूत्रं हलादिशेषः इति वर्तते। ततश्च अकः सवर्णे दीर्घः इति तु सूत्रं षष्ठाध्याये भवति इति वयं जानीमः। षष्ठाध्यायस्य प्रथमपादस्य प्रथमं सूत्रं भवति। तर्हि किं कथयन् अस्ति अत्र पूर्वम् अन्तरङ्गं परं बहिरङ्गं कस्य सवर्णदीर्घस्य। तर्हि पूर्वं नाम ह्रस्वं पूर्वशास्त्रं वर्तते परं शास्त्रं किं वर्तते हलादिशेषः एवं खलु ह्रस्वः इति पूर्वशास्त्रं हलादिशेषः इति परशास्त्रं तत्र सम्बन्धः वर्तते वा इति किं कथयितुम् इष्यते इति नाम पूर्वम् अन्तरङ्गं परं बहिरङ्गम् इति न्यायेन अयं न्यायः इतः पूर्वं क्वापि चर्चितः इति नाम तिङन्ते चर्चितः इति सद्यः मम तु उपस्थितं नास्ति। तत्त्वबोधिनिकारस्तु अत्र भिन्नमेव कथयति कथयन् अस्ति आपाततः अयं हेतुः ह्रस्वस्य आङ्गत्वेन बहिरङ्गत्वात् अन्तरङ्गं सवर्णदीर्घं प्रति परत्वोपन्यासस्य अयुक्तत्वात् तेन तु आपाततः अयं हेतुः आश्रितः वर्तते वस्तुतः सः हेतुः आश्रयणीयः इति नास्ति इति कथयति तत्त्वबोधिनिकारः। परन्तु एषः प्रतिपादयन् अस्ति किं प्रतिपादयन् अस्ति इति नाम सवर्णदीर्घस्य पूर्वम् अन्तरङ्गं परं बहिरङ्गम् इति कथयति। तर्हि तत्र ह्रस्वः इति यत् शास्त्रं वर्तते तत् शास्त्रम् अस्माभिः पूर्वं वर्तते इत्युच्यते। परशास्त्रं यद् वर्तते तत् शास्त्रं हलादिशेषः इति वर्तते। तत्र सम्बन्धः वर्तते वा इति नाम सवर्णदीर्घः यः वर्तते तद् ह्रस्वः इति शास्त्राय अन्तरङ्गत्वं भजेत हलादिशेषः इति शास्त्राय बहिरङ्गत्वं भजेत एवं यदि व्याख्यायते तर्हि ह्रस्वः इति शास्त्रं प्रति अन्तरङ्गत्वं यदि तस्य वर्तते तर्हि तु तत्र तस्य अन्तरङ्गत्वात् सवर्णदीर्घस्य प्राप्तिः भवति परन्तु वाराणादाङ्गं बलीयः इत्यनेन निवृत्तिः तु अस्माभिः पठिता एव परन्तु परत्वाच्च इति कथनस्य अपेक्षा का पुनः परं बहिरङ्गं परतः यद् विद्यते किं
हलादिशेषः तत्कृते बहिरङ्गत्वम् इति व्याख्यानमत्र न युज्येत इति मया काचित् कल्पना क्रियमाणा वर्तते। कथयति इति न्यायेन बहिरङ्गत्वादित्यर्थ इति न्यायं पुरस्कृत्य अत्र बहिरङ्गत्वं वर्तते कस्य सवर्णदीर्घस्य अन्तरङ्गत्वं ह्रस्वः इत्यस्य एव वर्तते इति एतावत् विवरणेन अत्र पठनेन ज्ञायते। परन्तु विषयः पूर्णतया स्पष्टतां न गच्छन्नस्ति। अतः वयम् एकं कार्यं कुर्मः, अत्र शेखरं पश्यामः, सः किं कथयति अवधानेन शृणुमः। मम पुरतः शेखरः वर्तते, सः कथयति परत्वाच्चेति नागेशः कथयति अस्य परकालप्राप्तिकत्वादित्यर्थः। एतावत्तु एषः अपि उक्तवान्। कः नाम इतः एव आदाय बालमनोरमाकारः अपि उक्तवान् परकालप्राप्तिकत्वात् इति। नाम परकाले अस्य प्राप्तिः भवति, परन्तु सा परकालप्राप्तिः कथम् इति शेखरकारः तत्र परकालप्राप्तिकत्वात् इत्यस्यापि अर्थम् अस्य भावं कथयन् अस्ति। कथयति एवञ्च अभ्यासविकारे बाध्यबाधक अभावेन बाध्यबाधकभावाभावेन ह्रस्वहलादिशेषयोः युगपत्प्रवृत्तौ नाम ह्रस्वस्य हलादिशेषस्य च युगपत्प्रवृत्तिः भवति कदा उख उख अतुस् इत्यवस्थायाम् एवं खलु। ततः परकालः दीर्घः एवं खलु। नाम आदौ तत्र नाम बाध्यबाधकभावः ह्रस्वहलादिशेषयोः मध्ये नास्ति, अतः युगपद् उभौ प्रवर्तेते। यतोहि अभ्यासविकारयोः बाध्यबाधकभावः नास्ति। अपि च यावता हलादिशेषः न लभ्येत तावता दीर्घस्य प्राप्तिः न भविष्यति खलु। अतः हलादिशेषस्य आदौ प्रवृत्तिः भविष्यति। सम्यक्। तत्रैव यदि अभ्यासविकारः अन्योपि कश्चन वर्तते तस्यापि युगपत् तत्रैव प्रवृत्तिः भविष्यति, नाम ह्रस्वः अपि तत्रैव प्रवृत्तः भविष्यति। सम्यक्। अतः अभ्यासविकारयोः बाध्यबाधकभावः नास्ति इति कृत्वा ह्रस्वहलादिशेषयोः युगपत्प्रवृत्तौ तदनन्तरमेव तत्र दीर्घः प्रवर्तते, एवं किल। तदेव कथयति ततः परकालो दीर्घः इति अन्तरङ्गत्वात् दीर्घत्वं स्यात् इति न वाच्यम् इति भावः। नाम तत्र अन्तरङ्गत्वम् अस्य वर्तते कस्य दीर्घत्वस्य इति न वक्तव्यम् इति भावः वर्तते कस्य परत्वाच्च इत्यस्य एव। तर्हि किञ्चित् अत्र नाम तदेव द्राविडप्राणायामं पुरस्कृत्य किञ्चित् सरलस्य अपि विषयस्य गहनाभिप्रायः इव अत्र भाति। पूर्वम् अन्तरङ्गं परं बहिरङ्गम् इति तु बालमनोरमाकारेण यदुक्तं तत् स्वारस्यं तु इतोपि ज्ञेयं वर्तते। परन्तु शेखरकारः इत्थं कथयन् अस्ति। नाम परकालः दीर्घः वर्तते अत्र। नाम आदौ युगपत्प्रवृत्तिः ह्रस्वहलादिशेषयोः भवति, ततः परकालः दीर्घः, नाम तदनन्तरं दीर्घस्य प्रवृत्तिः भवति इति। परन्तु तत्तु अन्तरङ्गं वर्तते, अतः अन्तरङ्गत्वात् दीर्घत्वं स्यात्, नाम दीर्घत्वम् अत्र प्रवर्तेत, एवं खलु। परकालप्राप्तिकत्वात् इति खलु उक्तं, दीर्घत्वं तत्र प्रवर्तेत तन्न भवेत्। तर्हि नाम अन्तरङ्गत्वात् दीर्घत्वं स्यात् इति न वाच्यम् इति पूर्वपक्षिणः कृते तत्र उच्यमानं वर्तते। ततः परकालः दीर्घः इति अन्तरङ्गत्वात् दीर्घत्वं स्यात् इति नैव वक्तव्यम्, एवं खलु। अतः अत्र तदेव नाम विशिष्टं स्वारस्यं विवक्षितं वर्तते। तदेव अन्ततः नाम अन्तरङ्गत्वात् दीर्घत्वमत्र न प्रवर्तते, ह्रस्वः एव आदौ अत्र प्रवर्तते इत्येव परत्वाच्च इति वचनेनापि वक्तुम् इष्टं वर्तते इति शेखरस्य पङ्क्तिम् आदाय तस्य स्वारस्यम् आदाय यथामति अत्र यत्नं कुर्मः। शेखराभिप्रायः कः वर्तते इति अवगन्तुं चिन्तनं कृत्वा यत्नं कुर्मः।
इतः अग्रे इतोपि सरलतया अथवा अत्र व्याख्यानम् इतोपि सरलतया कथं स्यात् इति तत्तु चिन्तनीयं वर्तते, द्रष्टव्यं वर्तते। व्याख्यान्तरेषु हिन्द्यादिव्याख्यादिषु तु तत्र परत्वात् अस्य प्रवृत्तिः भवति इति उक्त्वा एव विषयः समापितः वर्तते। तत्र एतादृशी चर्चा एव न कृता वर्तते। तथापि अपि च तत्त्वबोधिनीकारं यदि पश्यामः, सः अपि एतं पक्षं कथयति, आपाततः अयम् अपरः हेतुः कश्चन आश्रितः वर्तते इति कथयन्नस्ति। तस्य हेतोः अपेक्षा एव अस्ति इति नास्ति, यतोहि वारणादाङ्गं बलीयः इत्यनेनैव खलु सिद्ध्यति इत्येव सः कथयन्नस्ति। आपाततः अयं हेतुः ह्रस्वस्य आङ्गत्वेन बहिरङ्गत्वात् अन्तरङ्गं सवर्णदीर्घं प्रति परत्वस्य उपन्यासस्य अयुक्तत्वात् इति। परकालिकत्वात् इति तु प्रौढमनोरमायामपि अर्थः कृतः वर्तते इति द्रष्टव्यं सम्यक् इति। शेखरकारस्य तस्य अनुसर्तुः बालमनोरमाकारस्य च मतं पुरस्कृत्य अस्य प्रयोजनम् अस्माभिः अत्र दृष्टं वर्तते सम्यक्। अतः अलम् अत्रत्येन चिन्तनेन इति अहं चिन्तयामि। विशेषेण भवन्तः इतोपि जिज्ञासां कर्तुम् इच्छन्ति तर्हि शेखरस्य अपि व्याख्याः द्रष्टव्याः, प्रौढमनोरमायाः अपि व्याख्याः द्रष्टव्याः। ताः व्याख्याः दृष्ट्वा इतोपि अत्र सूक्ष्म स्पष्टता अस्माभिः प्राप्तुं शक्या सद्यः अलम् इति चिन्तयामि। अस्तु, अग्रे इदानीं गच्छामः। उङ्खतीथि इति कथयति। आम्, इदानीं तत्र उङ्खतीथि तु भिन्नः विषयः, परन्तु ततः पूर्वम् अस्माभिः पुनः पृष्ठे गन्तव्यं वर्तते। उखि इत्यतः उख इत्यतः धातवः आरब्धाः वर्तन्ते खलु। उख इत्यतः आरभ्य ऋगिलिगि इति गत्यर्थाः एतावन्तः धातवः सन्ति। तेषां रूपाणि अस्माभिः द्रष्टव्यानि वर्तन्ते। सम्यक्। तर्हि लिटि कथं रूपाणि? उवोख ऊखतुः ऊखुः, उवोखित ऊखथुः ऊख। मध्यमपुरुषेऽपि अवधानं कुर्वन्तु, अभ्यासस्य असवर्ण इत्यादिकं सर्वं भविष्यति। उवोखित ऊखथुः ऊख, उवोख ऊखिव ऊखिम, एवं रीत्या रूपाणि लिटि भविष्यन्ति। लुटि ओखिता ओखिता नाम गुणः, पुगन्तलघुपदगुणः भविष्यति अग्रे सर्वत्रापि। सम्यक्। अस्तु। ओखिता ओखितारौ ओखितारः, ओखितासि ओखितास्थः ओखितास्थ, ओखितास्मि ओखितास्वः ओखितास्मः। लृट् ओखिष्यति ओखिष्यतः ओखिष्यन्ति ओखिष्यसि ओखिष्यथः ओखिष्यथ, ओखिष्यामि ओखिष्यावः ओखिष्यामः। लोट् ओखतु ओखतात् ओखताम् ओखन्तु, ओख ओखतात् ओखतम् ओखत, ओखानि ओखाव ओखाम। तत्र लङ्लकारः आडागमः भविष्यति, आडश्चैत्यनेन वृद्धिः। औखत् औखताम् औखन्, औखः औखतम् औखत, औखानि नैव औखम् औखाव औखाम। लिङ् ओखेत् ओखेताम् ओखेयुः ओखेः ओखेतम् ओखेत ओखेयम् ओखेव ओखेम। आशीर्लिङ् उख्यात्। अत्र गुणः न भवति, यतो यासुटः किदाशिषि इत्यनेन कित्तुम् उच्यते खलु, अतः गुणः न भविष्यति। अतः उख्यात् उख्यास्ताम् उख्यासुः, उख्याः उख्यास्तम् उख्यास्त, उख्यासम् उख्यास्व उख्यास्म। सम्यक्। ततः विधिलिङ्लकारः नैव लुङ्लकारः औखीत् औखिष्टाम् औखिषुः, औखीः औखिष्टम् औखिष्ट, औखिषि औखिष्वहि औखिष्महि। सम्यक्। तदनन्तरम् औखिष्यत् लृङ्लकारः औखिष्यत् अत्रापि आडागमः एवं खलु। औखिष्यत् औखिष्यताम् औखिष्यन्, औखिष्यः औखिष्यतम् औखिष्यत, औखिष्यम् औखिष्याव औखिष्याम। सम्यक्। तदनन्तरम् उखि
इति धातुः द्रष्टव्यः वर्तते। तस्य अत्र रूपं दत्तं वर्तते। पूर्वं यावन्तः धातवः ऋगि लिगि एतावन्तः पठिताः खलु, तेषाम् एकम् एकं रूपम् अग्रे कथयन्नस्ति। अतः पूर्वं ये धातवः पठिताः तत्रापि सम्बन्धः, अत्र यत् क्रियापदं प्रचलति तत्रापि सम्बन्धम्, इतः सम्बन्धं संस्थाप्य अस्माभिः अग्रे गन्तव्यं वर्तते। पश्यामः, कः धातुः पठितः? उख् इति पठितः। कथितः सः धातुः? 88-तमः। अग्रिमः कः अस्ति? उखि इति वर्तते, इदित् वर्तते। 29-तमः सः धातुः। तस्य एकं रूपम् अत्र कथयन् अस्ति। किम्? उङ्खति इति। सम्यक्। आम्, तर्हि कथं तस्य रूपाणि? उङ्खति नाम इदित्वान्नुं भवति, अनुस्वारः परसवर्णत्वादिकं च भवति। उङ्खति, उङ्खतः, उङ्खन्ति, उङ्खसि, उङ्खतः, उङ्खतः, उङ्खामि, उङ्खावः, उङ्खामः। तदनन्तरं नाम नुमः विधानानन्तरम् अयं धातुः इजादिः तु अस्ति एव, गुरुमान् अपि सम्पद्यते संयोगे गुरु इति कारणात्। अतः आमः अनुप्रयोगः भवति। उङ्खान् चकार, उङ्खान् चक्रतुः, उङ्खान् चक्रुः, उङ्खान् चकर्थ, एवं खलु? इत्येवम् आसीत् खलु लिट्लकारे। तत्र मध्यमपुरुषे गुणादिकं भवति खलु। उङ्खान् चकर्थ, उङ्खान् चक्रथुः, उङ्खान् चक्र, एवं किल? ततः उङ्खान् चकार, उङ्खान् चकर, णलुत्वमो इति न विस्मर्तव्यम्, एवं किल? अतः तत्र उङ्खान् चकार, उङ्खान् चकर, उङ्खान् चक्रुव, उङ्खान् चक्रुम। सम्यक्। एवं भू इत्यस्य अनुप्रयोगे उङ्खां बभूव, उङ्खां बभूवतुः, उङ्खां बभूवुः, उङ्खां बभूविथ, उङ्खां बभूवथुः, उङ्खां बभूव, उङ्खां बभूव, एवं खलु? उत्तमपुरुषस्य एकवचने उङ्खां बभूव, उङ्खां बभूविव, उङ्खां बभूविम। अग्रे अस् धातोः अनुप्रयोगे उङ्खामास, उङ्खामासतुः, उङ्खामासुः, उङ्खामासिथ, उङ्खामासथुः, उङ्खामास, उङ्खामास, उङ्खामासिव, उङ्खामासिम। सम्यक्। अग्रे लुट् वर्तते। उङ्खिता, उङ्खितारौ, उङ्खितारः, उङ्खितासि, उङ्खितास्थः, उङ्खितास्थ, उङ्खितास्मि, उङ्खितास्वः, उङ्खितास्मः। व्याख्याता अपि कथयन्नस्ति उङ्खतीति इदित्वान्नुम् अस्तु, तदस्माभिः उक्तमेव। अग्रे लृट्लकारः। उङ्खिष्यति, उङ्खिष्यतः, उङ्खिष्यन्ति, उङ्खिष्यसि, उङ्खिष्यथः, उङ्खिष्यथ, उङ्खिष्यामि, उङ्खिष्यावः, उङ्खिष्यामः। तदनन्तरं तत्र लोट्लकारः। उङ्खतु, उङ्खतात्, उङ्खताम्, उङ्खन्तु, उङ्ख, उङ्खतात्, उङ्खतम्, उङ्खत, उङ्खानि, उङ्खावः, उङ्खामः। सम्यक्। तदनन्तरं लङ्लकारः, आडागमः। औङ्खत्, औङ्खताम्, औङ्खन्, औङ्खन्, औङ्खः, औङ्खतम्, औङ्खत, औङ्खम्, औङ्खाव, औङ्खाम। विधिलिङ्गलकारः। उङ्खेत्, उङ्खेताम्, उङ्खेयुः, उङ्खेः, उङ्खेतम्, उङ्खेत, उङ्खेयम्, उङ्खेव, उङ्खेम। आश्रिलिङ्गलकारः। उङ्ख्यात्, उङ्ख्यास्ताम्, उङ्ख्यासुः, उङ्ख्याः, उङ्ख्यास्तम्, उङ्ख्यास्त, उङ्ख्यासम्, उङ्ख्यास्व, उङ्ख्यास्म। ततश्च लुङ्लकारः। औङ्खित्, औङ्खिष्टाम्, औङ्खिषुः, औङ्खीः, औङ्खिष्टम्, औङ्खिष्ट, औङ्खिषम्, औङ्खिष्व, औङ्खिष्म। लृङ्लकारः। औङ्खिष्यत्, औङ्खिष्यताम्, औङ्खिष्यन्, औङ्खिष्यः, औङ्खिष्यतम्, औङ्खिष्यत, औङ्खिष्यम्, औङ्खिष्याव, औङ्खिष्याम। सम्यक्। तदनन्तरं मूले ववाख इति कथयति। तत्र अग्रिमः धातुः भवति। पृष्ठे गत्वा पश्यामः यदि वख इति, अयमपि गत्यर्थकः, एते सर्वे गत्यर्थकाः वर्तन्ते। 30-तमः धातुः भवति।
तस्य लिटः रूपं प्रदत्तं वर्तते। लटि तु कथं रूपाणि? वखति वखतः वखन्ति, वखसि वखतः वखथ, वखामि वखावः वखामः। लिटि प्रदत्तं वर्तते। ववाख इति कथयति वखधातोः णलि उपधा वृद्धिः। सम्यक् कथयति ववखतुः नाम द्विवचने अत्र ववखतुः भवति। मूलरूपं दत्तमस्ति खलु ववखतुः। कथयति वादित्वात् एत्वाभ्यासलोपो न। कुतः? निषेधः खलु पठितः। कः? न शसददवादिगुणानाम् इति। अतः ववाख ववखतुः ववखुः, ववखिथा ववखथुः ववाख, ववाख ववख विकल्पेन उपधा वृद्धिः अणित्वं विकल्पेन भवति। अतः अणित्वपक्षे एव वृद्धिः, तदभावपक्षे तु वृद्धिरपि न। अतः ववाख ववख, ववखिव ववखिम एवं रूपाणि। सम्यक्। तदनन्तरं एवं लुट् वखिता वखितारो वखितारः, वखितासि वखितास्थः वखितास्थ, वखितास्मि वखितास्वः वखितास्मः। तदनन्तरं लृट् वखिष्यति वखिष्यतः वखिष्यन्ति, वखिष्यसि वखिष्यथः वखिष्यथ, वखिष्यामि वखिष्यावः वखिष्यामः। तदनन्तरं लोट् वखतु वखतात् वखतां वखन्तु, वख वखतात् वखतं वखत, वखानि वखाव वखाम। लङ् अवखत् अवखताम् अवखन्, अवखः अवखतम् अवखत, अवखम् अवखाव अवखाम। विधिनिङ् वखेत वखेतां वखेयुः, वखेः वखेतं वखेत, वखेयं वखेव वखेम। आशीर्लिङ् वख्यात् वख्यास्तां वख्यासुः, वख्याः वख्यास्तं वख्यास्त, वख्यासं वख्यास्व वख्यास्म। लुङ्लकारे तत्र इदानीम् अत्र नाम अकारः ह्रस्वः वर्तते। अतः अतोहलादेर्लघोः इत्यनेन विकल्पेन वृद्धिरपि न विस्मर्तव्या। अतः अवाखीत् अवखीत् अवाखिष्टाम् अवाखिष्टम् अवखिष्टां द्विवचने कथम्? अवाखिष्टाम् अवखिष्टाम् अवाखिषुः अवखिषुः। मध्यमपुरुषे अवाखीः अवखीः, अवाखिष्टम् अवखिष्टम् अवाखिष्ट अवखिष्ट, अवाखिषम् अवखिषम् अवाखिष्व अवखिष्व अवाखिष्म अवखिष्म एवं रूपाणि लुङि। सम्यक्। तदनन्तरं तत्र वखि इति अग्रे धातुः भवति। तत्र वङ्खति इति कथयति वखिधातोः इति त्वान्नुं ववङ्ख। पूर्वं गच्छामः यदि तर्हि 30 नैव 30 न 31 अत्र मूले सङ्ख्यायां दोषः जातः। मम टीकायां, भवतां टीकायां तु शुद्धमपि स्यात्, एवं खलु? तत्र मम मूले न, भवतां मूले तु शुद्धमपि स्यात्। मम मूले वख इति 31,100 वर्तते, वखि इत्यपि 31,100 वर्तते। परन्तु अग्रे पुनः सम्यक् जातं। कथं? यतोहि मख इति 32,100 वर्तते। अतः वखि इति धातुः यः अस्ति सः 31,100तमः इति तत्र शुद्धं कर्तव्यं। सम्यक्। अस्तु, तर्हि वखि धातु इदित्वान्नं भविष्यति। अतः वङ्खति वङ्खतः वङ्खन्ति, वङ्खसि वङ्खतः वङ्खथ, वङ्खामि वङ्खावः वङ्खामः, एवं किल? तदनन्तरं लङि ववङ्ख ववङ्खतुः ववङ्खुः, ववङ्खिथ ववङ्खतुः ववङ्ख, ववङ्ख ववङ्खिव ववङ्खिम एवं रीत्या रूपाणि भविष्यन्ति। अत्र तदेव अणलुप्तमो वा इति वा अतोपधायाः इति वा न भवति। कुतः? अत्र उपधायाम् अकारः एव न भवति। अस्तु, ततः अणलुप्तमो इति स्यात्, परन्तु फलं नास्ति। अस्तु, लुटि वङ्खिता वङ्खितारो वङ्खितारः वङ्खितासि वङ्खितास्थः वङ्खितास्थ, वङ्खितास्मि वङ्खितास्वः वङ्खितास्मः। लृटि
वङ्खिष्यति वङ्खिष्यतः वङ्खिष्यन्ति वङ्खिष्यसि वङ्खिष्यथः वङ्खिष्यथ वङ्खिष्यामि वङ्खिष्यावः वङ्खिष्यामः। तदनन्तरं वङ्खतु वङ्खतात् वङ्खतां वङ्खन्तु वङ्ख वङ्ख वङ्खतात् वङ्खतं वङ्खत वङ्खानि वङ्खावः वङ्खामः। लङ् अवङ्खत् अवङ्खताम् अवङ्खन् अवङ्खः अवङ्खतम् अवङ्खा अवङ्खत अवङ्खम् अवङ्खाव अवङ्खाम। लिङ् वङ्खेत वङ्खेतां वङ्खेयुः वङ्खेः वङ्खेतं वङ्खेत वङ्खेयं वङ्खेव वङ्खेम। आशीर्लिङ् वङ्ख्यात् वङ्ख्यास्तां वङ्ख्यासुः वङ्ख्याः वङ्ख्यास्तं वङ्ख्यास्त वङ्ख्यासं वङ्ख्यास्व वङ्ख्यास्म। लुङ् अवङ्खीत् अवङ्खिष्टाम् अवङ्खिषुः अवङ्खीः अवङ्खिष्टम् अवङ्खिष्ट अवङ्खिषम् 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 अवङ्खिष्व अवङ्खिष्म। लृङ् अवङ्खिष्यत् अवङ्खिष्यताम् अवङ्खिष्यन् अवङ्खिष्यः अवङ्खिष्यतम् अवङ्खिष्यत अवङ्खिष्यम् अवङ्खिष्याव अवङ्खिष्याम। मेखतुः इति कथयति। मूले धातुं पश्यामः। मखधातुः वर्तते। सम्यक् अस्तु। अस्य आदौ तु लटि वदामः। 32-100तमः धातुः कः? मखधातुः। यतोहि सर्वत्र सङ्ख्याः परतः पठ्यमानाः वर्तन्ते धातुपाठे। अस्तु तर्हि मखति मखतः मखन्ति मखसि मखतः मखथ मखामि मखावः मखामः। सम्यक्। लिटि ममाख द्विवचने तु एत्वाभ्यासलोपः भविष्यति यतोहि कित्परकत्वं वर्तते। एकः मध्येनादेशादेर्लिटि इत्यनेन तन्न विस्मर्तव्यं। सम्यक्। अतः मेखतुः मेखुः थलिचसेटि मेखिथ मेखथुः मेख। सम्यक्। उत्तमपुरुषे ममाख मेखिव मेखिम एवं रूपाणि। सम्यक्। तदनन्तरं तत्र अग्रे लुटि मखिता मखितारो मखितारः मखितासि मखितास्थः मखितास्थ मखितास्मि मखितास्वः मखितास्मः। लृट् मखिष्यति मखिष्यतः मखिष्यन्ति मखिष्यसि मखिष्यथः मखिष्यथ मखिष्यामि मखिष्यावः मखिष्यामः। लोट् मखतु मखतात् मखतां मखन्तु मख मखतात् मखतात् मखतं मखत मखानि मखाव मखाम। लङ् अमखत् अमखताम् अमखन् अमखः अमखतम् अमखत अमखानि अमखाव अमखाम। तदनन्तरं लिङ् मखेत् मखेतां मखेयुः मखेः मखेतं मखेत मखेयं मखेव मखेम। आशीर्लिङ् मख्यात् मख्यास्तां मख्यासुः मख्याः मख्यास्तं मख्यास्त मख्यासं मख्यास्व मख्यास्म। तदनन्तरं लङि अतोहलादेर्लघोः इति स्मर्तव्यम्। अमाखीत् अमखीत् अमाखिष्टाम् अमखिष्टाम् अमाखिषुः अमखिषुः अमाखीः अमखीः अमाखिष्टम् अमखिष्टम् अमाखिष्ट अमखिष्ट अमाखिषम् अमखिषम् अमाखिष्व अमखिष्व अमाखिष्म अमखिष्म। लृङ्लकारे अमखिष्यत् अमखिष्यताम् अमखिष्यन् अमखिष्यः अमखिष्यतम् अमखिष्यतम् अमखिष्यत अमखिष्यम् अमखिष्याव अमखिष्याम। सम्यक्। एवं मूले अपि मेखतुः इति रूपं दत्तं वर्तते। मङ्खति इति कथयति। अग्रे कथयति मङ्खति नाम कोष्ठके पाठः प्रदत्तः वर्तते। एषः अपि पाठः क्वचित् पुस्तकेषु न दृश्यते, परन्तु अत्र तु अस्ति। भवतु अस्ति चेत् अस्ति इति सद्यः मत्वा अग्रे गच्छामः। मङ्खति इति कथयति मखिधातोः इदित्वान् ममङ्खेति कथयति संयुक्तहल्मध्यस्थत्वात् एत्वाभ्यासलोपौ न। एवं खलु 33-100तमः धातुः खलु मखि इति। एवं तर्हि रूपाणि वदामः। लटि
मंखति मंखतः मंखन्ति मंखसि मंखतः मंखतः मंखामि मंखावः मंखामः लङि ममंख ममंखतुः ममंखुः ममंखिथ ममंखथुः ममंखा ममंख ममंखिव ममंखिम इति लिटि च रूपाणि अत्र बोध्यानि। सम्यक्। अग्रे लुट् मंखिता मंखितारो मंखितारः मंखितासि मंखितास्थः मंखितास्थ मंखितास्मि मंखितास्वः मंखितास्म। लृट् मंखिष्यति मंखिष्यतः मंखिष्यन्ति मंखिष्यसि मंखिष्यथः मंखिष्यथ मंखिष्यामि मंखिष्यावः मंखिष्यामः। लोट् मंखतु मंखतात मंखतां मंखन्तु मंख मंखतात मंखतं मंखता मंखानि मंखाव मंखाम। लङ् अमंखत् अमंखताम् अमंखन् अमंखः अमंखतम् अमंखथ अमंखानि अमंखम् अमंखाव अमंखाम। विधिलिङ् मंखेत मंखेतां मंखेयुः मंखेः मंखेतं मंखेत मंखेयं मंखेव मंखेम। आशीर्लिङ् मंख्यात् मंख्यास्तां मंख्यासुः मंख्याः मंख्यास्तं मंख्यास्त मंख्यासं मंख्यास्व मंख्यास्म। लुङ् अमंखीत अमंखिता अमंखीत अमंखिष्टाम् अमंखिषुः अमंखीः अमंखिष्टम् अमंखिष्ट अमंखिषम् अमंखिष्व अमंखिष्म। लुङि जातानि खलु। इदानीं लृङि अमंखिष्यत् अमंखिष्यताम् अमंखिष्यन् अमंखिष्यः अमंखिष्यतम् अमंखिष्यत अमंखिष्यम् अमंखिष्याव अमंखिष्याम। सम्यक्। अग्रे कथयति नखति नङ्खतीति कथयति णोनः इति नत्वं णख इत्यस्य णत्वं भविष्यति। मूलं गच्छामः नाम पृष्ठे गच्छामः। किं कथयति तत्र णख धातुः वर्तते 34 तदनन्तरम् अणखि इति धातुः वर्तते 35 अनयोः धातोः रूपाणि अधुना वदामः। उभयत्र धातुद्वयमपि णोपदेशं वर्तते, अतः णोनः इत्यनेन नत्वं भवति इति भावः। अस्य एकमेकं क्रियापदम् अत्र मूले प्रदत्तं वर्तते, अतः नखधातोः रूपाणि वदामः। नखति नखतः नखन्ति नखसि नखतः नखथ नखामि नखावः नखामः। सम्यक्। एत्वाभ्यासलोपौ भविष्यतः यत्र यत्र निमित्तानि सन्ति तत्र तत्र। सम्यक्। अतः तत्र अग्रे कथं रूपाणि इति चेत् ननाख नेखतुः नेखुः ननाख नेखतुः नेख ननाख नेखिव नेखिम। सम्यक्। नेखिथ इति मध्यमपुरुषे अवधानं कर्तव्यम्। इदानीं लुट्। सम्यक्। अतः लुटि तत्र रूपाणि भविष्यन्ति। नखिता नखितारो नखितारः एवं खलु। ततः नखितासि नखितास्थः नखितास्थ नखितास्मि नखितास्वः नखितास्मः। तदनन्तरं लृट् नखिष्यति नखिष्यतः नखिष्यन्ति नखिष्यसि नखिष्यथः नखिष्यथ नखिष्यामि नखिष्यावः नखिष्यामः। लोट् नखतु नखतात् नखतां नखन्तु नख नखतात् नखतं नखत नखानि नखावः नखामः नखाव नखाम। नित्यङ्गितः लोटो लङ्घवति इति भवति खलु। अतः अग्रे अनखत् अनखताम् अनखन् अनखः अनखतम् अनखत अनखम् अनखाव अनखाम। लिङ् नाम विधिलिङ् नखेत नखेतां नखेयुः नखेः नखेतं नखेत नखेव नखे नखेव नखेयं नखेव नखेम। सम्यक्। आशीर्लिङ्गि नख्यात् नख्यास्तां नख्यासुः नख्याः नख्यास्तं नख्यास्त नख्यासं नख्यास्व नख्यास्म। लुङि रूपद्वयम् एवं खलु। अपि च लटि अपि उत्तमपुरुषे एकवचने रूपद्वयं खलु। तत् स्मर्तव्यं। ननाख ननख णलुत्तमो वा। सम्यक्। अस्तु। अग्रे लुङि लुङि स्मः वयं तु। अतो हलादेर्लघुः इत्यनेन विकल्पेन वृद्धिः
अतः अनाखीत अनाखीत अनखीत अनाखिष्टाम् अनखिष्टाम् अनाखिषुः अनखिषु अनाखीः अनखीः अनाखिष्टम् अनखिष्टम् अनाखिष्ट अनखिष्ट अनाखिषम् अनखिषम् अनाखिष्व अनखिष्व अनाखिष्म अनखिष्म एवं रूपाणि। सम्यक्। ततः लृटि अनखिष्यत् नैव लृङि अनखिष्यत् अनखिष्यताम् अनखिष्यन् अनखिष्यः अनखिष्यतम् अनखिष्यत अनखिष्यम् अनखिष्याव अनखिष्याम एवं रूपाणि। इदानीं णखि अत्र इदित्वान् नुं भविष्यति इति विशेषः। अतः नङ्खति एकं रूपम् एकं क्रियापदं मूले अपि प्रदत्तं वर्तते, अन्यानि वयं वदिष्यामः। नङ्खति नङ्खति नङ्खतः नङ्खन्ति नङ्खसि नङ्खतः नङ्खतः नङ्खामि नङ्खावः नङ्खामः। सम्यक्। लिटि ननङ्ख ननङ्खतुः ननङ्खुः ननङ्खितः ननङ्खतुः ननङ्ख ननङ्ख ननङ्खिव ननङ्खिम। लुटि नङ्खिता नङ्खितारो नङ्खितारः नङ्खितासि नङ्खितास्थः नङ्खितास्थः नङ्खितास्मि नङ्खितास्वः नङ्खितास्मः। लृट् नङ्खिष्यति नङ्खिष्यतः नङ्खिष्यन्ति नङ्खिष्यसि नङ्खिष्यथः नङ्खिष्यथ नङ्खिष्यामि नङ्खिष्यावः नङ्खिष्यामः। लोट् नङ्खतु नङ्खतात् नङ्खतां नङ्खन्तु नङ्ख नङ्खतात् नङ्खतं नङ्खत नङ्खानि नङ्खाव नङ्खाम नङ्खानि नङ्खाव नङ्खाम। लङ् अनङ्खत् अनङ्खताम् अनङ्खन् अनङ्खः अनङ्खतम् अनङ्खत अनङ्खम् अनङ्खाव अनङ्खाम। लिङ् नङ्खेत नङ्खेतां नङ्खेयुः नङ्खेः नङ्खेतं नङ्खेत नङ्खेयं नङ्खेव नङ्खेम। आशीर्लिङ् नङ्ख्यात् नङ्ख्यास्तां नङ्ख्यासुः नङ्ख्याः नङ्ख्यास्तं नङ्ख्यास्त नङ्ख्यासं नङ्ख्यास्व नङ्ख्यास्म। लुङ् अनङ्खित अनङ्खिष्टाम् अनङ्खिषुः अनङ्खीः अनङ्खिष्टाम् अनङ्खिष्ट अनङ्खिषम् अनङ्खिषम् अनङ्खिष्व अनङ्खिष्म। लृङ् अनङ्खिष्यत् अनङ्खिष्यत् अनङ्खिष्याव नैव अनङ्खिष्यत् अनङ्खिष्यत् अनङ्खिष्यताम् अनङ्खिष्यन् अनङ्खिष्यः अनङ्खिष्यतम् अनङ्खिष्यत अनङ्खिष्यम् अनङ्खिष्याव अनङ्खिष्याम एवं रूपाणि। अग्रे रख रखि व्याख्याता कथयति रखति इति कथयति णलितु उपधः वृद्धिः रराख अतुसादौ एत्वाभ्यासलोपौ रेखतुः इत्यादिः। रङ्खति इदित्वान् नुं ररङ्ख पश्यामः मूले तत्र कथयति मूले अस्ति। अग्रे रख रखि रख इति 37उत्तरशततमः धातुः रखि इति 37उत्तरशततमः च धातुः। सम्यक्। अस्तु। तर्हि रख धातोः गत्यर्थकः अयमपि। अतः कथं रूपाणि भवन्ति। रखति रखतः रखन्ति रखसि रखतः रखथ रखामि रखावः रखामः। लिटि रराख रेखतुः रेखुः रेखित रेखतुः रेख रराख ररख रेखिव रेखिम। सम्यक्। लुटि रखिता रखितारौ रखितारः रखितासि रखितास्थः रखितास्थ रखितास्मि रखितास्वः रखितास्मः। लृट् रखिष्यति रखिष्यतः रखिष्यन्ति रखिष्यसि रखिष्यथः रखिष्यथ रखिष्यामि रखिष्यावः रखिष्यामः। सम्यक्। अग्रे लोट् रखतु रखतात् रखतां रखन्तु रख रखतात् रखतं रखत रखानि रखाव रखाम। तदनन्तरं लङ् अरखत् अरखताम् अरखन् अरखः अरखतम् अरखत अरखन् अरखाव अरखाम। तदनन्तरं लिङ् रखेत रखेतां रखेयुः रखेः रखेतं रखेत रखेयं रखेव रखेम। आशीर्लिङ् रख्यात् रख्यास्तां रख्यासुः रख्याः रख्यास्तं रख्यास्त रख्यासं रख्यास्व रख्यास्म। सम्यक्। लुङ्
तदेव अतो हलादेर्लघोः अराखीत् अरखीत् अराखिष्टाम् अरखिष्टम् अराखिष्टाम् अरखिष्टाम् अराखिषुः अरखिषुः अराखीः अरखीः अराखिष्टम् अराखिष्टम् अराखिष्ट अरखिष्ट अराखिषम् अरखिषम् अराखिष्व अरखिष्व अराखिष्म अरखिष्म सम्यक् लृट् नैव लृङ् अरखिष्यत् अरखिष्यताम् अरखिष्यन् अरखिष्यः अरखिष्यतम् अरखिष्यत अरखिष्यम् अरखिष्याव अरखिष्याम सम्यक् रखि इत्यस्य वदामः अधुना नुमागमः भविष्यति अतः रङ्खति रङ्खतः रङ्खन्ति रङ्खसि रङ्खथः रङ्खथ रङ्खामि रङ्खावः रङ्खामः लिटि ररङ्ख ररङ्खतुः ररङ्खुः ररङ्ख ररङ्खिव ररङ्खथुः ररङ्ख ररङ्ख ररङ्खिव ररङ्खिम एवं खलु लुटि रङ्खिता रङ्खितारो रङ्खितारः रङ्खितासि रङ्खितास्थः रङ्खितास्थ रङ्खितास्मि रङ्खितास्वः रङ्खितास्मः लृट् रङ्खिष्यति रङ्खिष्यतः रङ्खिष्यन्ति रङ्खिष्यसि रङ्खिष्यथः रङ्खिष्यथ रङ्खिष्यामि रङ्खिष्यावः रङ्खिष्यामः खलु लोट् रङ्खतु रङ्खतात् रङ्खतां रङ्खन्तु रङ्खरङ्खतात् रङ्खतां रङ्खतं रङ्खत रङ्खानि रङ्खाव रङ्खाम रङ्खानि अणत्वं भवेत् खलु रङ्खाणि एवं किल रङ्खाणि रङ्खाव रङ्खाम लङ् अरङ्खत् अरङ्खताम् अरङ्खन् अरङ्खः अरङ्खतम् अरङ्खत अरङ्खम् अरङ्खाव अरङ्खाम सम्यक् विधिलिङ् रङ्खेत रङ्खेतां रङ्खेयुः रङ्खेः रङ्खेतं रङ्खेत रङ्खेयं रङ्खेव रङ्खेम आशीर्लिङ् रङ्ख्यात् रङ्ख्यास्तां रङ्ख्यासुः रङ्ख्याः रङ्ख्यास्तं रङ्ख्यास्ता रङ्ख्यासं रङ्ख्यास्व रङ्ख्यास्म लुङ् अरङ्खीत् अरङ्खिष्टाम् अरङ्खिषुः अरङ्खीः अरङ्खिष्टम् अरङ्खिष्ट नैव अरङ्खीः अरङ्खिष्टम् अरङ्खिष्ट अरङ्खिषम् अरङ्खिष्व अरङ्खिष्म आशीर्लिङ् नैव लृङ् लकारे अरङ्खीत् अरङ्खिष्यत् अरङ्खिष्यताम् अरङ्खिष्यन् अरङ्खिष्यः अरङ्खिष्यतम् अरङ्खिष्यत अरङ्खिष्यम् अरङ्खिष्याव अरङ्खिष्याम सम्यक् अग्रे लख इति धातुः वर्तते सम्यक् तत्र उच्यते नाम मूले पूर्वं पश्यामः लख लखि इति रूपद्वयम् अस्ति 38-तमः धातुः लख इति 39-तमः धातुः लखि इति च भवति सम्यक् अतः तत्र लखधातोः आदौ रूपाणि वदामः व्याख्यात्रा तत्र न किमपि उक्तम् अस्ति मूले रूपम् एकमेकं दत्तं वर्तते रखति लख लख इत्यस्य एवं लख इत्यस्य मूले विरूपं न दत्तं वर्तते रेखति रेखतुः इति वर्तते तदनन्तरं साक्षात् एखति नाम रेखति रेखतुः रङ्खन्ति इति अस्ति तदनन्तरं साक्षात् इङ्खति इत्यस्य नाम इखधातोः विषये इख इखि इत्यस्य विषये उक्तं वर्तते परन्तु वयं तु लखलखि इत्यपि मूले पश्यन्तः स्मः पृष्ठे अतः तानि अपि रूपाणि अत्र वदिष्यामः तदनन्तरम् इखधातोः विषये अग्रे इखधातौ प्रवेक्ष्यामः अस्तु तर्हि रखधातोः लख इति धातोः आदौ रूपाणि लखति लखतः लखन्ति लखसि लखतः लखथ लखामि लखावः लखामः एत्वाभ्यासलोपौ अत्र भविष्यतः ललाख लेखतुः लेखुः लेखित लेखतुः लेख ललाख ललख अणलुत्वमो वा एवं खलु ललाख ललख लेखिव लेखिमा एवं खलु लुटि लेखिता लेखितारो लेखितारः लेखितासि लेखितास्थः लेखितास्थ लेखितास्मि लेखितास्वः लेखितास्मः नैव लखिता लखितारो लखितारः लखितासि लखितास्थः लखितास्थः लखितास्मि लखितास्व लखितास्मः ल अस्ति न तु ले लखिष्यति लखिष्यतः लखिष्यन्ति लखिष्यसि लखिष्यतः लखिष्यथः लखिष्यामि लखिष्यावः लखिष्यामः लखतात् लखतां लखन्तु लखलखतात् लखतं लखत लखानि लखाव लखाम लङ् अलखत् अलखताम् अलखन् अलखः अलखतम् अलखत अलखम् अलखाव अलखाम लिङ्
लखेत लखेतां लखेयुः लखे लखेतं लखेत लखेयं लखेव लखेम आशीर्लिङ् लख्यात् लख्यास्तां लख्यासुः लख्याः लख्यास्तं लख्यास्त लख्यासं लख्यास्व लख्यास्म विधिलिङ्गे अतो हलादेर्लघो इति रूपद्वयम् अलाखीत अलखीत अलाखिष्टाम् अलखिष्टाम् अलाखिषुः अलखिषुः अलाखीः अलखीः अलाखिष्टम् अलखिष्टम् अलाखिष्ट अलखिष्ट अलाखिषम् अलखिषम् अलाखिष्व अलखिष्व अलाखिष्म अलखिष्म ततः तत्र किमस्ति अग्रे लृङ्लकारः अलखिष्यत् अलखिष्यताम् अलखिष्यन् अलखिष्यः अलखिष्यतम् अलखिष्यत अलखिष्यम् अलखिष्याव अलखिष्याम सम्यक् लखिधातोः रूपाणि अग्रिमे पाठे वक्ष्यन्ते अद्यतनपाठः अत्रैव उपसंह्रियते मङ्गलं कुर्मः श्रौद्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरदिवं तोष्टूयमानोऽप्यगुणो विभ्रुविजयतेतरा पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः नमः सर्वेभ्यः श्रोतृभ्यः एवञ्च भुवादिप्रकरणस्य अस्य अस्माकं क्रमे 70तमः एषः पाठः सम्पन्नतां गतः।